विचार सार परमा आद्यां जगद्व्यापिनीं वीणा पुस्तक धारिणीमभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम्। अयि भोः मान्यमानाः सज्जनप्रवराः देवभाषा पोषकाः सर्वदा हि गीर्वाणवाण्या स्वजीवनं समुन्नयन्तः विद्यमानाः मम प्रिय श्रोत्री बान्धवाः संस्कृत साप्ताहिक्याः अस्मिन् अधिवेशने विनूतनैः चित्ताकर्षकैः विषयैः सह समुपस्थिता अहं निधि झाः भवद्भ्यः समेभ्यः संस्कृतैः सुगन्धितैः पुष्पैः स्वागतं व्याहरामि। द्राक्षाम्लानमुखी जाता शर्करा चाश्मतां गता सुभाषितरसस्याग्रे सुधाभीता दिवङ्गता इत्ययं श्लोकः सुभाषितस्य महत्त्वं सारयति। अतः मनोहर सुभाषितवचनेन मङ्गलं कुर्वन्तः कार्यक्रमं प्रति प्रविशामः। सुभाषितं श्रावयति साधना शर्मा। सर्वोपनिषदो गावः दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। अर्थात समस्त उपनिषद गायें हैं, कृष्ण दूध दुहने वाले हैं, पार्थ अर्जुन बछड़ा है, विद्वान दूध पीने वाले हैं एवं अमृत रूपी गीता दूध है। अत्युत्तमा प्रस्तुतिः साधुवादाः महोदयायै। साम्प्रतं प्रसङ्गप्रभागमनुगच्छामः। सुमनोहर गीत गायनेन सर्वान् तोषयति रिङ्कू जोशी। विनोद मोद मोदितादयोदयोज्ज्वलान्तरा निशुम्भ शुम्भ दम्भ दारिणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा अमन्द नन्दी नन्दिनी धरा धरेन्द्र नन्दिनी प्रतीर्ण क्षीण तारिणी सदार्य कार्यकारिणी तदन्धकान्त कान्त कप्रियेश कान्त कान्तका मुरारी कामचारी काममारी धारिणी शिवा अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निमेष वीक्षिता जितस्व शिञ्जिताले कुञ्ज पुञ्ज मञ्जु गुञ्जिता समस्त मस्तकस्थिता निरस्त कामकस्तवा ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसाः अधीन दीन हीन वारि हीनमान जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम् विलोललोचना जितोजितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणी निराश्रयाश्रयाश्रयेश्वरी सदा वरीयसी करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। साधु सन्तोषिताः स्मः। भोः श्रोतारः, जानन्त्येव भवन्तः
साम्प्रतिके युगे जगति जायमानाः सर्वे अंशाः सर्वैः अवश्यं ज्ञातव्याः मन्तव्याः इति। अतः समग्रस्य विश्वस्य वार्तां सम्प्रतिं श्रावयति कामना। प्रधानमन्त्रिणा नरेन्द्रमोदिना भारतीय जीवन बीमा निगम इत्यस्य बीमा शक्ति योजनायाः शुभारम्भः हरियाणायाः पानीपत जनपदे महाराणा प्रताप औद्योगिक विश्वविद्यालये कृतः। प्रधानमन्त्री नरेन्द्रमोदी नवदिल्ल्यां तमिळभाषीय कवेः सुब्रह्मण्यस भारती इत्येतस्य सम्पूर्णकार्ये सङ्ग्रहस्य विमोचनं कृतवान्। प्रोदीरितवान् यत् समृद्ध भारतस्य प्रत्येकजनस्य च सशक्तीकरणाय सुब्रह्मण्य भारती वर्यस्य दृष्टिः सर्वान् प्रेरयति। सर्वोच्चन्यायालयेन आदेशः प्रदत्तः यत् देशे पूजास्थल अधिनियमस्य अन्तर्गतं कानिचन नूतनानि प्रकरणानि पञ्जीकृतानि न भविष्यन्ति। आम आदमी पार्टी इति दलेन आगामिने दिल्ली विधानसभा निर्वाचनाय 20 प्रत्याशिनां द्वितीय सूची प्रकाशिता। राज्यसभायाः अध्यक्षं जगदीप धनखड़ः इत्येनं विरुध्य विपक्षेन अविश्वास प्रस्तावः प्रस्तुतीकृतः। धन्यवादाः। सम्प्रति ज्ञानविज्ञानमिति प्रभागः आरभ्यते। विदन्त्येव सर्वे यत् अत्र कश्चित् विपश्चित् स्व अनुभवेन ज्ञानसञ्चिकया च अस्मभ्यं मार्गदर्शनं विदधाति। अद्य अस्माभिः साकम् अस्मिन् ज्ञानविज्ञान इत्याख्ये साक्षात्कार प्रभागे उपस्थितो वर्तते मध्यप्रदेशस्य सागरस्थे स्वामी विवेकानन्द विश्वविद्यालये संस्कृत विभागाध्यक्षः डॉक्टर सुखदेव वाजपेयी महोदयः। स्वागतमस्ति अत्र भवताम् आकाशवाण्याम्। नमो नमः श्रोतारः। अद्य अस्माभिः साकम् अस्मिन् ज्ञान विज्ञान इत्याख्ये साक्षात्कार प्रभागे उपस्थितो वर्तते मध्यप्रदेशस्य सागरस्थे स्वामी विवेकानन्द विश्वविद्यालये संस्कृत विभागाध्यक्षः डॉक्टर सुखदेव वाजपेयी महोदयः। स्वागतमस्ति अत्र भवताम् आकाशवाण्याम्। भूयान् धन्यवादः निधि महोदय। सर्वेभ्यश्च श्रोतजनेभ्यः नमो नमः। अस्तु महोदय, यथा अहं विजानामि यत् भवान् वर्तमानकाले भारतीय भाषा मञ्चस्य संयोजकत्वेन कार्यभारं निभालयति। तावत् संस्कृत भाषायाः संवर्धनाय के पदक्षेपाः अपेक्षिताः भवितव्याः? कृपया स्वीय विचारान् प्रकटयतु। भगिनी निधि जी, मया पूर्वमपि उक्तं यत् भारतीय भाषा मंच द्वारा अनेके प्रयासाः क्रियन्ते एव। पुनरपि वयं विज्ञानेन सह आत्मज्ञानमपि विकासयितुम् इच्छामः। यतोहि यावत् अध्यात्मस्य विज्ञानस्य च समन्वयो न भविता तावत् मानवः सुविकसितां यात्रां न पूर्णां कर्तुं शक्नोति। अतः यदि वयं विश्वगुरुपटले भवितुं वाञ्छामः तर्हि संस्कृत प्रग्रहं ग्रहणीयं भविष्यति। कश्चन अपि देशः केवलं विज्ञानम् अवलम्ब्य विश्वगुरुं भवितुं न शक्यते। तदर्थं संस्कारः संस्कृतश्च विशेषतया महत्त्वं स्थापयति। एतत् सर्वं च भारते संस्कृतभाषया एव सम्भवमिति निश्चप्रचम्। शोभनम् उक्तवान् भवान्। महोदय, एका जिज्ञासा अपरा इयम् अस्ति यत् अध्यापनकाले भवान् संस्कृतभाषां प्रति कानि काठिन्यानि अनुभूतवान्? यतोहि साम्प्रतिके समये तु भाषायाः कृते अनेके कार्यक्रमाः कार्याणि च प्रचलितानि सन्तीति। ततः संस्कृतभाषायाः विकासमार्गः कीदृशो वर्तते भवतां दृष्ट्याम्? एवमस्ति निधि जी, अहं तु वाराणस्याम् अधीतवान्, अतः मत्कृते तु किमपि काठिन्यं नाभवत्। वाराणसी तु विद्यायाः किं वा संस्कृतविद्यायाः राजधानी एव। तत्र खलु वायौ एव अस्याः सौन्दर्यं प्रसृतमस्ति। आबालवृद्धं सर्वे तत्र विद्वांसः एव इति वक्तुं शक्यते। अपि च मत्समयेऽपि सम्पूर्णानन्द संस्कृत विश्वविद्यालये संस्कृतभाषायामेव अध्ययनम् अध्यापनं भवति स्म। यदा भाषा सम्भाषणमाध्यमिका भवति तदा काठिन्यं न भवति, परम् अन्यत्र बालाः काठिन्यम् अनुभवन्ति, यतोहि अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः। यदि अध्यापकाः रटनपद्धति द्वारा एव विषयम् अवबोधयिष्यन्ति तदा छात्राः
ताम जटिलां विज्ञाय अध्ययनात् पराजेष्यन्ते। शास्त्रस्य रटनम् आवश्यकम्, तेन शास्त्रं सुरक्षितं भवति मस्तके। परं व्यवहारिकं भाषायामपि रटन पद्धतौ करिष्यते चेत् दुर्बोध्यं स्यात्। अतः लघु लघु वाक्य निर्माण द्वारा संभाषण पद्धति शिक्षणीयाः सर्वैः। एकेन वाक्य निर्माणेन बहूनि वाक्यानि छात्राः स्वयमेव रचेयुः इति प्रयासः कार्यः। तेन ते आत्मविश्वस्ताः भविष्यन्ति। अहमपि वक्तुं समर्थः भवामि, वाक्य संरचनां जानामि इति विचार्य सुखिनः भविष्यन्ति। तदा काठिन्यं व्यपगच्छति। सुष्ठुक्तं भवता। अस्तु आचार्य, अस्माकं श्रोतृजनेभ्यः प्रतिपादयतु कृपया वैश्विकमञ्चे संस्कृतम् आदाय कीदृशानि कार्याणि प्रचलन्ति, विश्वगुरुत्वाय भारतेन के प्रयासाः विहितव्याः। भगिनी निधि जी, मया पूर्वमपि उक्तं यत् भारतीय भाषा मंच द्वारा अनेके प्रयासाः क्रियन्ते एव। पुनरपि वयं विज्ञानेन सह आत्मज्ञानमपि विकासयितुम् इच्छामः। यतोहि यावत् अध्यात्मस्य विज्ञानस्य च समन्वयो न भविता तावत् मानवः सुविकसितां यात्रां न पूर्णां कर्तुं शक्नोति। अतः यदि वयं विश्वगुरुपटले भवितुं वाञ्छामः तर्हि संस्कृत प्रग्रहं ग्रहणीयं भविष्यति। कश्चन अपि देशः केवलं विज्ञानम् अवलम्ब्य विश्वगुरुं भवितुं न शक्यते। तदर्थं संस्कारः संस्कृतश्च विशेषतया महत्त्वं स्थापयति। एतत् सर्वं च भारते संस्कृतभाषया एव सम्भवमिति निश्चप्रचम्। अस्तु शोभनं तावत् भवते अस्मै बहुमूल्य समय प्रदानाय अहं निधिः तिवारी आकाशवाणी पक्षतः धन्यता वचांसि समर्पयामि। नमो नमः। अहमपि साधुवादं व्याहरामि भवत्यै यत् भवती मामत्र आहूतवती। श्रोतृभ्यश्च जनेभ्यः मां श्रवणाय भूयान् साधुवादः। नमो नमः। अमीषाम् आचार्याणां वाण्या नितराम् आनन्दिताः स्मः। तेभ्यः धन्यवादाः। अधुना वयं संस्कृतदिग्दर्शनप्रभागे वर्तामहे। विदितमेव यत् संस्कृतभाषा अतिप्राचीनतमा परम्परा च। इयं हि भाषा प्रतियुगं नवनवमात्मानं प्रस्फुरति समाविष्करोति च। इत्यतः सदैव अत्र नूतनाः विचाराः विद्यन्ते एव। संस्कृतजगति जातानि कृत्स्नानि कार्याणि अत्र उद्यन्ते। तदिदं श्रावयति सुषमा कुमारी। सर्वेभ्यः विभागाध्यक्षैः अङ्गीभूतसम्बद्धशास्त्री महाविद्यालये प्रधानाचार्यैः सूचिताः यत् माननीय कुलपति महोदयेन आचार्य प्रथम पाठ्यक्रमीय सत्रे नामाङ्कनस्य तिथिः डिसेम्बर् मासस्य 16 तारिका निर्धारिता। सहैव उपशास्त्री सत्रे उत्तीर्ण छात्राणां कृते शास्त्रे प्रथम सत्रे प्रवेशाय अंकित दिनाङ्केषु नामाङ्कनस्य अवसरः अपि प्रदत्तः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये आचार्य प्रथम सत्रे नामाङ्कन तिथिः घोषिता। ये छात्राः आचार्य कक्षायां प्रविष्टुमिच्छन्ति तेषां कृते अन्तिमा तिथिः डिसेम्बर् मासस्य 16 तारिका निर्धारिता। नामाङ्कनानि डिसेम्बर् 8 दिवसात् प्रारब्धाः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये राष्ट्रिय सेवा योजना द्वारा विकसित भारत डायलॉग यंग लीडर इत्यस्मिन् विषये सोमवासरे साक्षात् प्रणालिकया उपवेशनस्य आयोजनं सञ्जातम्। मनाली स्थलात् संस्कृत विश्वविद्यालयस्य 4 सदस्यात्मिकं स्वयंसेवक दलं निवर्तितम्। सिंहवारा संस्कृत विश्वविद्यालये मानव अधिकार दिवसे विशिष्ट कार्यक्रमः आयोजितः। गीता जयन्ती महोत्सवः असम विश्वविद्यालये संस्कृत विभागेन समायोजितः। तत्रत्य कुलपति प्रोक्तं यत् जीवनस्य प्रत्येकस्मिन् क्षेत्रे मार्गः प्रशस्यते। श्रीमद्भगवद्गीता। साधुवादाः भवत्यै। बालाः सर्वदा सरलस्वान्ताः नूतन विचारोन्मुखाः भवन्ति। अतः संस्कृतभाषायां रुचेः ज्ञानस्य च संवर्धनाय बालमनोहारिभिः कथाभिः उपस्थितः विद्यते सुरेश शर्मा। प्रियाः बालाः, अद्य अस्माकं विषयः जलाशयः। बालाः, एकः जलाशयः। जलाशये वर्षाकाले बहुजलम् आयाति। तस्मिन् मण्डूकाः, मीनाः, कच्छपाः, कर्कटाश्च भवन्ति। जलाशये नानावर्णानि कमलानि विकसन्ति। कमलेषु भ्रमराः
गुञ्जन्ति। मन्दः मन्दः वायुः प्रवहति। वायुः कमलानां सुगन्धं वहति। तित्तिलिकाः पुष्पेषु नृत्यन्ति। कलिकानां च रसं पिबन्ति। कमलानां वर्णः रक्तः पाटलः नीलः श्वेतश्च भवति। कमलानां शोभा सर्वेषां मनांसि हरति। लक्ष्मी देव्याः आसनमपि कमलमेव अस्ति। कमलस्य अपरं नाम नीरजं तोयजं वारिजं सरसिजं च अस्ति। धन्यवादः। दिव्या खल्वियं कथा अवश्यमेव बालाः सन्तुष्टाः भवेयुः इति विश्वसिमि। इदानीं संस्कृतजनन्याः सेवार्थं भाषाज्ञानमेव प्राथमिकं सोपानमिति विचिन्त्य कैश्चित् भाषानुवादैः अत्र स्वम् उपस्थापयति मुदिता वेतालः। प्रथमं वाक्यमस्ति मेघदूतं संस्कृत साहित्यस्य प्रसिद्धं खंडकाव्यम् अस्ति। पहला वाक्य है मेघदूत संस्कृत साहित्य का प्रसिद्ध खंडकाव्य है। अवधि में मेघदूत संस्कृत साहित्य के प्रसिद्ध खंडकाव्य होय। द्वितीयं वाक्यमस्ति मेघदूतं महाकवेः कालिदासस्य रचना अस्ति। दूसरा वाक्य है मेघदूतं महाकवि कालिदास की रचना है। अवधि में मेघदूत महाकवि कालिदास के रचना होय। तृतीयं वाक्यमस्ति अस्मिन् काव्ये यक्षेण मेघस्य माध्यमेन निज संदेशः प्रेषितः। तीसरा वाक्य है इस काव्य में यक्ष ने बादल के माध्यम से अपना संदेश भेजा है। अवधि में यह काव्यमा यक्ष बादल के माध्यम से आपन सनेसा भेजे हैं। चतुर्थं वाक्यमस्ति मेघं दूत रूपेण नियोज्य यक्षः तस्मै मार्गस्य विवरणं ददाति। चौथा वाक्य है मेघ को अपना दूत बनाकर यक्ष ने उसे रास्ता बताया। अवधि में बदरा का आपन दूत बनाई के वो का रास्ता बतावत है। पंचमं वाक्यमस्ति कालिदासेन वर्णितः मार्गः अधुनापि यथावत् दृश्यते। पांचवा वाक्य है कालिदास द्वारा वर्णित मार्ग आज भी उसी रूप में देखा जाता है। अवधि में कालिदास द्वारा बतावा राह आजौ वही रूप मा बाय। धन्यवादाः। प्रियाः बान्धवाः, भाग्याने रतम् अस्ति इति भारतम्। वयं खलु भारतीयाः सर्वदा सर्वविध कलाविषयेषु च अग्रेसराः एव स्मः। उत्साहो बलवानार्य नास्ति उत्साहात् परं बलम्। सोत्साहस्य हि लोकेषु न किञ्चिदपि दुर्लभम्। सत्यं खलु यदि आत्मविश्वासः उत्साहश्च सम्मिलिताः भवन्ति तर्हि असाध्यं कार्यं नैव विद्यते। अस्य निदर्शनरूपेण सानन्दं संसूचयमान नो मोमोत्ति हृत्पटलं यत् भारतस्य कीर्तिव पताकायाः प्रसारणं कुर्वन् आविश्वे चेस् स्पर्धायां विश्वस्तरे प्रथम स्थानम् अवाप्य कुमार गुकेशः भारतस्य प्रतिष्ठाम् अवर्धयत् इति अयं विषयः अस्माकं समेषामपि आनन्ददायकः वर्वर्ति। तं समग्रः भारतपरिवारः भृशम् अभिनन्दति। प्रियतमः श्रोतृगणः, वयमिदानीं कार्यक्रमस्य अन्तिमघट्टे वर्वृमः। अस्य कार्यक्रमस्य विषये भवतीनां च अभिप्रायः अस्मभ्यम् आत्यमूल्यः प्रोत्साहकश्च भवति। अतः sktyahiki@gmail.com संकेते स्वाभिप्रायं प्रकटय्य अस्मान् उपकुर्वन्तु इति ब्रुवाणा पुनः नूतनाङ्के नूतनांशैः मेलनं विज्ञापयति पुनरपि धन्यता कुसुमानि आविष्कुर्वती अहं निधि झाः विरमामि। जयतु संस्कृतं, जयतु भारतम्।